चैतन्य मत श्री कृष्ण नाथ भगवान की जय। हरि कले बड़े बाबा की जय। श्री गुरु वाले बड़े बाबा की जय। ओमकेश्वर बाबा भगवान की जय। वात्सल्य रत्नाकर विमल गुरुदेव की जय। क्षेत्रदार की गुरुदेव की दिगंबर गुरु की शांति धारा। जय श्री ओम नमः देव्या, जय श्री ओम नमः देव्या, जय श्री ओम नमः देव्या। श्री विकाराय नमः। ओम नमो अर्हते भगवते श्रीमती अक्षराशेष कर्मचाय तेजो मूर्ति नमः शांतिनाथाय शांतिकराय सर्वविघ्न प्रणाशनाय सर्वरोग प्रत्यय विनाशनाय सर्वकर्चुद्र विनाशनाय सर्वमरणामर विनाशनाय। ओम राम ह्रीं ओम राम श्री बाबूराजी धर्मपति श्रीमती अनिता देवी भक्तावर सुपुत्र श्रीश कनिका अमन डिम्पल मनशा भक्तावर मुद्रा भक्तावर मंत्राक्ष भक्तावर सुमंत्र भक्तावर परिवार चक्रवर्ती उदयपुर परिवार समस्त दिव्य महापुण्याभिषेक परिवार सर्व शांति करो करो शांति करो करो शांति करो करो। भगवान की हरि हरि बड़े बाबा की श्री गुरु वाले बड़े बाबा की ओमकेश्वर बाबा भगवान की वात्सल्य रत्नाकर विमल गुरुदेव की ये गुरुदेव की दिगंबर गुरु की।